योऽसौवज्रधरो देवः आदित्यानां प्रभुर्मदः सहस्रनयनशक्रः ग्रहपीडां व्यपोहतु। मुखं यस्सर्वदेवानां सप्तार्चिरमिदद्युदिः चन्द्रसूर्योपरागोत्थाम् अग्निस्पीडां व्यपोहतु यक कर्म साक्षी लोकानां यमो महिषवाहनह, चंद्र सूर्यो ग्रहपीडां व्यपोहतु। यच्छो गनाती पसाच्छाग, प्रलयानल सन्निभः, उग्रक करालो निर्यतिही, व्यपोहतु। नागपाशधरो पाश देवह, सदा मकरवाहनः वरुणो जलोकेशो यप्राणरूपो लोकानां वायुकृष्णमृगप्रियः चन्द्रसूर्योपरागोत्थां योऽसौनिधिपतिर्देवः खड्गशूलधरोवरः चन्द्रसूर्योपरा गोत्थां कलुषं मे व्यपोहतु योऽसौ शूलधरो रुद्रः शङ्करोपिषवाहनः चन्द्रसूर्योपरा गोत्थां दोषं नाशयतु